గోవింద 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 గోవింద. విదే విఖనసే నమః శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వ విఘ్నోపశాంతయే. శ్రీ గోవింద గోవింద గోవింద. అథ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్రీ శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే ఆదివరాహక్షేత్రే వెంకటాచలే కళ్యాణమండపే భగవత్ భాగవత ఆచార్యాణం సన్నిధౌ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతే అఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రీభూ నీలా సమేత శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణ మహోత్సవ కర్మాంగం అస్య యజమానస్య. అందరూ మీ గోత్రాన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవచ్శాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు. ఓం నమ సదసే నమ సదసస్పతయే నమ సఖీనాం పురోగానాం చక్షుషే నమో దివే నమ పృథివ్యే సప్రతదభాం మే గోపాయ ఏత సభ్యా సభాసదః తానింద్రియామదఃకర సర్వమాయురుపాసదాం సర్వేభ్య శ్రీ వైష్ణవేభ్యో నమః సర్వేభ్య శ్రీ మహాభాగవతేభ్యో నమః. ఇదం బ్రహ్మ పునీమహే బ్రహ్మా పునాతు. శ్రీవేంకటేశమతి సుందర మోహనాంగం శ్రీభూమికాంతమరవిందతలాయతాక్షం ప్రాణప్రియా పరమ పంకజ కంభుకంఠం బ్రహ్మేశ వంద్యవరదం అమృతం భజామి.
भृग्भद्रिकस्य बमरीच मध्ये स्थित्वा सने कुसुमये समधीरयन्तम् श्रीशास्त्रधारमखिलं विखणो मणीन्द्रं भूयो नमामि भवनैकगुरुं प्रसन्नं श्रीमते विघ्नसे नमः भृगुमरीच अत्रिकस्य मेभ्यो नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य त्वरितवक्त्रात्या पारिषत्याः परश्वतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये स्रौतस्मार्तादिकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः सूत्राणामन्यक्लुप्तानां नेत्रं यच्चस्तनीकृतम् सूत्रं वैखान संबंधे भगवत्कर्म सूचकम् ओं भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवा ननो मन्यतां प्राणानायम्याम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परव्यूह विभव अंतर्यामि अर्चावतार स्वरूपस्य श्री भूनिदा समेत श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यंजकर्मणि स्तंडिल परिधि परिस्तरण सर्वोपकरण सुत्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धि पुण्याहवाचनाक्यंक्रमकर्चन्नादो निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेन आराधनाक्यंजकर्मणि तरंगकरकाराधनं करिष्ये ओं धारासुरप्तशिरमानशेषधरच्चरिच्च परिपूरितेषु अपोभिगृह्णन् प्रतिमादकिष्ये कृणोमि दत्ताकं सुतरकं सुधर्मा इरवापश्यमा शिवतमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये ते शतंवरुणये सहस्रं यज्ञया पाशावितरा पुत्रा तेभ्यो न इन्द्रस्य विदोदविष्णुर्विश्वे देवा अमञ्जन्तमरुतस्वस्या अस्मिन् कुम्भे ओं वरुणमावाहयामि प्रचेतसमावाहयामि भक्ताम्रधरमावाहयामि यादस्पृमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्ताम्रधराय नमः यादस्पतये नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं सिंहटिकृतसमन्वितं जगापदं सर्गकेतं सुपुष्पर्धवाहनं पूर्वाषाढोत्तमं देवं दक्षिणामुखमर्चयेद आग्नेयुगिस्मादजामहे त्वा विश्वेशधात्वं हितो न शम्भो वैराजन्ते हृदयसत्तां प्रयिष्यामि देशो विपधानामनादर्यामे शस्तान्दरितां दधातु पद्माकारमण्डले बुम्बोः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुवाजिनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जयामावाहयामि सूत्रपतिर्गा समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानुवाजिने नमः सूत्रपत्ये नमः जयाय नमः सूत्रपतिर्गा समेत श्री विश्वक्सेनाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मात् राज्ञमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां प्रसमाप्तिना कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भरणज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापतिप्रगितां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा नदधे पदं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यति गतो व्रतानि पस्पशे इन्द्रस्य इत्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमेव चक्षुरादतं तद्विप्रासो विपन्यवो जाग्रवाकं सस्समिन्धरे विष्णोर्यत्परमं पदं द्रविणोदाद्रविणसस्तरस्य द्रविणोदास्सनरस्य प्रियं सते द्रविणोदा वीरपदे मिषन्न द्रविणोधारासते दीर्घमायुः सविता पश्चादात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सवितानुस्सवित सर्वदा आदिं सवितानो रासतां दीर्घमायुः यत्पुण्यं नक्षत्रं तत्पत्कुर्मीदोमव्युषं यदा वै सूर्यपदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते ओं भूः भूर्भुवस्वरं सदेवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत
श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यञ्जकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रमन्त पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ भूः पूर्वोक्तकर्मणि पूर्वोक्तनिमानाय पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणि स्वस्ति कर्मणि स्वस्तिर्ध्यास्महव्यैर्नमधोपसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः सतुञ्जीवेम समीराः ॐ भूः पूर्वोक्तकर्मणि पूर्वोक्तनिमानाय पुण्याहं वृद्धिं भवन्तो भ्रमन्त कर्मर्ध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्जे तथातन महेरणाय चक्षसे यो पश्चिमतमोरसस्तस्य भार्यते हनः उशतीरव मातरः तस्मारङ्गमामवो यस्य क्षयाय जन्मथा आपो जनयथा जनः ओं पवमानस्वर्जनः पवित्रेण विदर्शनिः यः पोदासपुनातमा पुनन्तमा देवजनाः पुनन्तमनमोधिया पुनन्त विश्व आजमः जातवेदः पवित्रपदे पवित्रेण पनाहिमा शुक्रेण देवदीत्यते अग्ने कृत्वा कृतोकं वृणे यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागाते यस्यै भक्ष्मीस्तनमो वीतपृष्ठाः तयामदन्तस्तमार्त्येष वयक्तुस्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनात् द्वादप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसापयोभिः अर्धावनी जिग्निये मा पुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपनता येनापो दिव्यं कुशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतकं रसं सर्वकं सपूतमश्नाति सुतितं मातरिष्वना पावमानीर्यो अध्येति ऋषिभिः संहृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी सुश्चयनीः सुदुःखा हि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हिदं पापमानीर्त्यशन्तुनः इमं लोकमथो अमं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पापमानी स्वश्चयनीः सुदुःखा हि घृतश्चितः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हिदं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमापुनात् सोमस्वस्त्यावरणः समीच्या यमो राजा प्रमृणाभिपुनातु मा जातवेदा मूर्त्यगिन्त्यापुनात् तच्छंयोरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातु भेषजं शिन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः प्रात्यान्तिषि देवार्त्वजो मार्जयन्तान् दक्षिणायान्तिषि मासाः पितरो मार्जयन्तां प्रतीत्यान्तिषि तथा पशमो मार्जयन्ताम् उदेत्यान्तिष्यामोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायान्तिषि दिग्नः संवत्सरो यज्ञवधर्मार्जयन्ताम् मदोधराधरैर्नायेभ्यो मार्जयन्ताम् वास्तोष्पदे प्रतजानी हस्मान् स्वामेशो अनमेवो भवानः यत्वे महे प्रतिदन्नो जुषश्वशन्न येधिद्विपदेशं चतुष्पदे वास्तोष्पदे शक्मया सकुं सदा ते सक्षीमहिरन्वया गातुमत्या आवह क्षेमवतयो ये वृण्णो यूयं पाद स्वस्तिभिः सदा नः अमीवः वास्तोष्पदे विश्वारूपाण्याविशन् सखा सुषेवयेथिनः अनोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्य दन्तोः तमकृतं पश्यति वेदशोको धातुप्रसादान् महिमानमीशं वरुणाय नमः विश्वक्सेनाय नमः पुनः पादर्घ्याजमनीयं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
ఓం భూః భూర్భువస్సువరామస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాక్కించకర్మణి ప్రతిశరబంధన దేవతారాధనం కరిష్యే. ఓం యమర్పయంత మనయో హవిర్యోజో హిడానర్విధా విరాజన్నే తమ్మయదోషాయస్యానాగ్నివినాని వదంతు. ఓం శేషమావాహయామి సహస్రతీర్థమావాహయామి అనంతమావాహయామి నాగరాజమావాహయామి రక్షాసూత్రాధిష్టాన దేవతాభ్యో నమః. శేషాయ నమః. ఆసనం సమర్పయామి. శేషాయ నమః. పాద్యం సమర్పయామి. అర్ఘ్యం సమర్పయామి. ఆచమనీయం సమర్పయామి. గుడోపహారం నివేదయామి. తాంబూలం సమర్పయామి. సర్వోపచారాన్ సమర్పయామి. ఓం స్వస్తి నో మిమీతామశ్వినా భగస్వస్తి దేవ్యదేతర నర్మణాః స్వస్తి పూషా అసూరో దధాతు స్వస్తి త్యావా పృథివీషు చేతునా స్వస్తయే వాయుమవప్రవామహే సోమం స్వస్తి భవానస్య యస్పతిః బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్య స్వస్తయే వైశ్వానరో వసూరగ్నిస్వస్తయే దేవామంత్రభవస్వస్తయే స్వస్తి నో రుద్రః పాత్వం హాసః స్వస్తి మిత్రావరుణ స్వస్తి మధ్యే రేవతే స్వస్తి న ఇంద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితే కృధి స్వస్తి మంధామనోజరేమ సూర్యాచంద్రమధా వివ పునరుదధరాజ్ఞాదాజానతా సంగామేమహి స్వస్తిజానంతారక్షమరిష్టనేమిం మహద్భూతం ద్వాయసం దేవతానాం అసురగ్నమింద్రాసకం సమత్సు బృహద్యశోనావామివారోహేమ అంభోముచామాంగిరా సంగయం స్వస్త్యాత్రేయం మనసా జటార్క్ష్యం ప్రియాతమానిశరణం ప్రబध्ये స్వస్తిహం బాధే శుభాయన్న అస్తే శుభాగం శుభాం. रक्षतु चक्रपूर्धं धनुः पूर्वकं सिक्तिर्दक्षिणमपरङ्गतो देचेन्नन्दकोधस्ताद्वासुकिरन्तरेष्वितरेस्त्राः विघ्नो विघ्नादेशो प्रसादादिन्द्रो भयात् दुःखाद्यमो वरुणो विक्रमात् कुमेरोर्धक्षयाची सर्वाभ्य पूनाभ्यः सम्यक् सुमनसः सर्वे रक्षन्तु
रयिः ककुत्मान् विदधद्विनष्टं रयमत्विधानम् तस्मै ककुत्रे विकटाय पित्रे नमः स्वस्तिदा विषस्पतिर्वृत्रः विमृधोपसि वृषेन्द्रः पुरयेतु न स्वस्तिदा भयङ्करः श्रीनिवासस्वामिनः रक्षाबन्धन धारणमुहूर्तः सुमुहूर्त अस्तु श्रिये जातश्रिय आनिरीजाय श्रियं वयोजरितृभ्यो दधाति श्रियं वधाना अमृतत्वमायन् भवन्ति सत्या सामिधामिदद्रौ श्रिय एवैनं दत्श्रियामा दधाति सन्ततमृजा वशत्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद स्वस्तिदा विषस्पतिर्वृत्रः विमृधावसि वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः श्रीदेव्यै नमः रक्षाबन्धनधारणमुहूर्त सुमुहूर्त अस्तु मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासमी ब्रह्मवर्चसः पितॄणां श्रोत्रं विष्णुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी रसने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्ययी महोधरणी महोत्यतिष्ठा स्वस्तिदा विषस्पतिर्वृत्रः विमृधावसि वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः भूदेव्यै नमः रक्षाबन्धनधारणमुहूर्तः सुमुहूर्त अस्तु विष्णुस्त्वां रक्षतु चक्रमूर्धं धनुः पूर्वगं शक्तिर्दक्षिणमपरं करोति चेन्नन्दकोधस्तात् वासुकिरन्तरे श्वितरे स्त्राः विघ्नो विघ्नाधीशो प्रसादादिन्द्रो भयात् दुःखाद्यमो वर्णो विक्रमात् कुबेरोर्धक्षयाची सर्वाभ्यः पूनाभ्यः सम्यक् सुमनसः सर्वे रक्षन्तु रक्षाबन्धनधारण मुहूर्त सुमुहूर्त अस्तु सुप्रतिष्ठितमस्तु पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यक्रमणे उपासनाग्नो अग्निप्रतिष्ठापनं करिष्ये ओम ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्ध आसीर्वान् ममक्ते इंद्र शुद्धो नागहि शुद्ध शुद्धा विरोधिभिः शुद्धो रयं निधार्य शुद्धो ममत्यसौम्यः इंद्र शुद्धो हिनो रयं शुद्धो रत्नानि दाशति शुद्धो वृत्राणि चक्षुषे शुद्धो वाजं शिदासि मयि देवाद्रविणमाजिदन्तां मय्यासीनस्तु मयि देवहूतिः दैव्याहोता रामनिषन्तपूर्वेरिष्टा स्यामधर्मासमीराः हव्याकोति सत्यामनसौमि ये नोमानिकाङ्कतमच्चनाहं विश्वे देवासु अधिपूजतामि देवी षडुर्वीरुर्कृणोद विश्वे देवास यः वीरयुद्धं माहास्महि प्रजगावातनोभिर्मारधामत्विषते सोमराजन् जातमेदो भुवनस्य रेतयः सिञ्चतपसो युज्यनिष्यते अग्निमश्वत्थाद्रिहव्यमाहकं शमे गर्भाञ्जनगण्यो मयो भूः घृतप्रदेको घृतयोनिरग्निकृते समिद्धो घृतमस्यान्नम् घृतप्रशस्त्वाचरितो वहन्ति घृतं पिबन् सुखिताजिक्षिदेवान् आयुर्ता अग्नि हविषोजुषाणो घृतप्रतीको घृतयो निरेधे घृतं पीत्वा मदजारगव्यं विदेवपुत्रमभिरक्षता दिमाम् हदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसवा ब्रह्मजिज्ञानं प्रथमं पुरस्तात् श्रीमतसुरजो वेन आवः समुद्रया पपवा अस्य पुष्टासतश्च योनमसतश्च वमः ओं भूब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनुकं सोमो अर्मन्तमाशुकं सोमो वीरङ्कर्मण्यं दधाते साधन्यं विदत्यकं च भेगं वितस्रवणं योदनाश तस्मै ओं भूस्वममावाहयामि ओं भवर्यज्ञाङ्कमावाहयामि भोगं सवरिन्दमावाहयामि ओं भूर्भवस्वस्तिन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्पन्नाकस्य पृष्ठे यजमानोऽस्ते सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं प्रोक्ष्या प्रोक्षयज्ञं देवतावर्धयत्पन्नाकस्य पृष्ठे यजमानोऽस्ते सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धीः
पवित्रेस्तो वैष्णव्येस्तो यज्ञेस्तो वायुभूतेस्तो विष्णोर्मनधा भूतेस्तो यज्ञस्य पावनेस्तः परशुरस पवित्रेस्तो वैष्णव्यो देवसविदप्रसवपुनात्तच्छत्रेण पवित्रेण वदो सूर्यस्य रश्मिभिः रामो देवीरग्रे पवो अग्रे गमोऽग्रयमं यज्ञं निगदाग्रे यज्ञमतिन्धत्त युष्मानिन्द्रो वृणीतपुत्रतूर्ये योऽयमिन्द्रमवृणीर्भं पुत्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि वाजं गच्छा प्रणय यज्ञं देवतावर्धयत्नागस्य पुष्णेयमानोऽस्ते सप्तर्हीनागं सुकृतां यत्र नागस्तत्रेमं यज्ञं यजमानत्यधीः ॐ प्रणया सोमापप्रणेष्यामि यजमानवाजं गच्छा प्रणय यज्ञं देवतावर्धयत्नागस्य पुष्णेयमानोऽस्ते सप्तर्हीनागं सुकृतां यत्र नागस्तत्रेमं यज्ञं यजमानत्यधीः ॐ प्रणया कोमप्रणीतसमप्रणयत्वापो देवी प्रणयानि यज्ञकं सुखं साधयन्तनः इदं वदन्ते कसपट्टाबदागसहस्रभूषं यजमानेन्यञ्चदीः प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुदावाहयामि रुद्रानावाहयामि अपवुपस्पृश्य श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवतविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतये दृष्टिर्वभामि ब्रह्मणे दृष्टिर्वभामि इन्द्राय दृष्टिर्वभामि अग्नये दृष्टिर्वभामि सोमाय दृष्टिर्वभामि अग्नये दृष्टिर्वभामि सोमाय दृष्टिर्वभामि अग्निशोमाभ्यां दृष्टिर्वभामि प्रजापतये दृष्टिर्वभामि ब्रह्मणे दृष्टिर्वभामि इन्द्राय दृष्टिर्वभामि वसुभ्यो दृष्टिर्वभामि मरुद्भ्यो दृष्टिर्वभामि रुद्रेभ्यो दृष्टिर्वभामि अपवुपस्पृश्याम् श्री महाविष्णवे दृष्टिं निर्वभामि बृहस्पतये दृष्टिं निर्वभामि मित्राय दृष्टिं निर्वभामि वरुणाय दृष्टिं निर्वभामि आदित्येभ्यो दृष्टिं निर्वभामि हस्तिभ्यां दृष्टिं निर्वभामि पूष्णे दृष्टिं निर्वभामि कक्षाय दृष्टिं निर्वभामि कक्षदेवतसोमाय दृष्टिं निर्वभामि औपासनयज्ञाय दृष्टिं निर्वभामि यज्ञदेवतविश्वेभ्यो देवेभ्यो दृष्टिं निर्वभामि सर्वदेवेभ्यो दृष्टिं निर्वभामि आद्यन्तप्रतिसृजामि चरन्तप्रतिसृजामि अग्नेद्योतरसि समिधसि स्वाहा अमृतमजवारुणमसि अन्तरिदगमरक्षोऽन्तरि आरातयः प्रतिष्ठं रक्ष प्रतिष्ठा आरातयः चित्तविस्थापनात् तच्छित्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्थापनात् तच्छित्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा देवस्वादपदापनात् तच्छित्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य अक्षत आज्य चरुभिः इमामे अग्निष्टगाधेन वसन्त्वेका च शतं च सहस्रं च युतं च नियतं च प्रियतं च अर्पणं च इन्यर्पणं च समुद्रस्य मध्यं च अन्तस्य परार्तस्य इमामे अग्निष्टगाधेन वसन्ते इन्द्राय नमः अग्नये नमः यमाय नमः नृतये नमः वरुणाय नमः वायमे नमः कुमेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोजसे नमः जराप्रभवे नमः विसर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवेतः प्रसुभा षष्टिशतसहस्राण्यगितमक्षयमर्पणमानय अयन्तयित्म आत्मा जातवेदस्तेनेत्यस्ववर्तस्वजेद्वर्तयदास्मान् प्रजगा पशुभिर्ब्रह्मवर्त्यसेनान्नाद्येन समेधाय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपावोपस्पृश्य श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवतसोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदेवतविश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्या ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्व स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यक्रमणे उपासनाग्नो आघारान्ते स्वरमन्त्र अक्षरक्रिया दोष प्रायश्चित्तार्थमतो देवादि षट्मैष्टमहोमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदः प्रसुभा ओम अतो देवा अवन्तरो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विक्रमे त्रेधा नदधेवदं समूढमस्य मागं सुरे स्वाहा त्रीणि पदा विक्रमे विष्णुर्गोपादाभ्यः
ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पशे इन्द्रस्य इत्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिमेव चक्षुरातरग् स्वाहा तद्विप्रासोऽपि पुण्यमोजाग्रवाकं सस्समिन्धरे विष्णोर्यत्परमं पदग् स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ सुव स्वाहा ॐ भूर्भुवस्सुम स्वाहा अदितेन्वमक्स्ताः अनुमतेन्वमक्स्ताः सरस्वतेन्वमक्स्ताः देवसमिदप्रासामीः जानते संकल्पमानं प्रकल्पमानं उपकल्पमानं उपक्लिप्तं क्लुप्तं श्रेयो वसीय आयत् संभूतं भूतं चित्रः केतु प्रभानाभान् संभाने ज्योतिष्मागस्तेजस्वान् नादभग्गस्तपन्न भीतपन्ने रोचनो रोचमानः शोभनः शोभमानः कल्याणः ओम नारायणं सकमलं सकलामरेन्द्रं वैखानसं मम गुरुं निगमागमेन्द्रं भृग्वत्रिगस्य मरीचमखान् मुनीन्द्रान् सर्वानहं कुलगुरून् प्रणमामि मूर्धना अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानाम् एकदमे पृथिव्यप्तेजो वायुव्याकाश अहङ्कारमहदव्यक्ताख्य सप्तावरणीरावृते अस्मिन् महदि ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्टदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथो भागे महानालायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीक वामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डि शुण्डादण्डोत्तम्भिते अमरावते तेजोपते संयमने रक्षोपते सिन्धुपते गन्धवत्यलकावते यशोपतेत्यष्टदेव पुरी विराजिते इंद्राग्नि यम निरृति वर्णवायु कुबेर ईशानाख्य अष्टलोकपालक परिपालिते लोकालोकाचलवर्गिते लवनेक्षुसुरा सर्पितधिक्षेर सुत्तोदकाख्य सप्तार्णव परिवृते जम्भो प्लक्ष कुशक्रौञ्च शाकशाल्मलि पुष्पराख्य सप्तद्वीपद्वीपिते मा
माहेन्द्रमलय सख्य अदृक्षद्विन्ध्यमान यात्राख्य सप्तकुल पर्वत विराजिते भारत किं पुरुषहारीलामृतभद्राश्वकेतकमालक हिरण्यकरमणक कुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकशेरुताम्रकभस्ति पुण्डाक गन्धर्व सौम्यवर्ण भरताख्य नवखण्डानां मध्ये भरतखण्डे मम अनेक जन्मसु यह जन्म निचायेत क्षणपर्यन्तं बाल्ययौवनकौमारवार्धके सदहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरिरक्षयार्धं दश पूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीभागलोहितधामा तपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तने सूर्यमण्डलपर्यन्तं कृतनासेर्वर्षसहस्रावधाने एकैकतनापकर्षणक्रमेण सर्वनास्यपकर्षण संहितकाले श्रीहरिलोके निवाससित्यर्थं त्रिगुणीकृत अग्निष्टोम अतिरात्राप्तोर्यामशान्तपनवाजबीजपौण्डरीकास्त्वमेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विध मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपरे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतारस्वरूपस्य श्री भूनीलासमेत श्री श्रीनिवास स्वामिनः श्री विखनो मुनीन्द्रमदानुसारविर्भृक्वादिभिर्मन्वादिभिर्वशिष्टादिभिः दिव्य महर्षिभिः रिक्तकुह्य धर्मपुराण इतिहास कल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेक कोटि ब्रह्मांड नायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यमंगल विग्रहस्य शंखचक्रशार्ंग कौमोदकी नंदकस्य श्रीमतो वैकुंठ नायकस्य श्रीमत वैखानस भगवत शास्त्रोक्त मार्गेण आंगीरस बारहस्पत्य भारद्वाजत्रयारुहेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अंतर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आंगीरस बारहस्पत्य भारद्वाजत्रयारुहेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारण भूषस्य मूल प्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रय कर्मणो ख्यादिवशात् उत्पत्ति स्थितिलय कारण भूषस्य श्री महाविष्णोः परमासुदेव शर्मणः पौत्राय आंगीरस बारहस्पत्य भारद्वाजत्रयारुहेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुट मकुट मणि गण विजृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीरस बारहस्पत्य भारद्वाजत्रयारुहेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय दिव्यपीताम्बरधराय दिव्यमाल्योभि शोभिताय निजावताराय स्वर्णगरुड वाहनारूढ़ाय अचिन्त्य दिव्याद्भुत नित्य यौवन स्वाभाव लावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय ऋग्यजस्सामाधर्वण सकल वेदाध्यायिनीं भार्गवत्स्यमन आपनवान और्ववेन्द्र मञ्जारुहेय प्रवरान्विता भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसीमित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अयोनिजां भृगोः संगल्पतनयां उत्तर फल्गुणी नक्षत्रे कन्या रासौ जातायां श्री श्रीदेवी नाम्नीमिमां कन्यां दास्यामि। ऋग्यजस्सामाधर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रयारुहेय प्रवरान्विता काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसीमित पादारविन्दां श्री महाविष्णोः अत्यन्त मनोहरीं अत्यन्त सौन्दर्यवतीं बहु श्यामलाङ्गीं कश्यप प्रजापतेः संकल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीमिमां कन्यां दास्यामि। कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगीर्षया कन्यां सालङ्कृतां साध्वीं सुशीलाय समेतसेत् प्रयतोऽहं प्रगच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः मिमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तो अस्तु।
ఓం ప్రజాపతి సోమకం రాజానమసృజత తంత్రయో వేదాన్వసృత్యంత తాన్ హస్తే కురుతా అథ సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతమే కంఠే బధ్నామి శుభగే సాజీవ శరద శతం శ్రీదేవ్యై నమః మాంగళ్యధారణ ముహూర్త సుముహూర్త అస్తు ఓం ప్రజాపతి సోమగుం రాజానమసృజత తంత్రయో వేద అన్వసృత్యంత తాన్ హస్తే కురుతా అథ సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతమే కంఠే బధ్నామి శుభగే రక్షధ్వం భువనత్రయం ధ్రువంతే రాజా వర్ణో ధ్రువంతే వో బృహస్పతిః ధ్రువంత ఇంద్రస్యాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం భూదేవ్యై నమః మాంగళ్యధారణ ముహూర్త సుముహూర్త అస్తు श्रीपदे पुरुषोत्तमस्य श्रीमतिखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यक्रमणि उपासनाग्नौ प्रधान होमं होष्ये अतितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविद प्रसुभा ओम अग्निरेण प्रथमो देवतानागं सोऽस्य प्रजामुच्यन्त भाषात् ततयकं राजावरणो न मञ्जनां यथेयक स्त्रीपौत्रमकन्नरो धात् स्वाहा यमामग्निस्त्राय ताङ्गारभत्यं दीर्घमायुः असून्योऽवस्था जीवदामस्तमदा पौत्रमानन्दमेव प्रबुध्यतां यज्ञ स्वाहा इमं मे व्रणस्तुर्नेह मध्यादिप्रणय तामवस्यराजके स्वाहा तत्त्वायामि ब्रह्मणा वन्दमानस्ताशास्ति इदमानो हविर्भिः
अहेडमानो वरणेह बोदृशकं समान आयु प्रमोषि स्वाहा तन्नो अग्निवृणस्य विद्वान् देवस्य हेडो वयासतिष्ठाः यजिष्ठो वह्निनमस्सोषडानो विश्वान् द्वेषागं सिप्रममध्यस्मत् स्वाहा सत्वन्नो अग्निवमो भमोते नेतिष्ठो अस्यापशतो व्यष्टौ अवचक्षुणो वरणकुमरानो वेहमृदेकं सहमो नयेति स्वाहा तमग्ने अयास्या सन्मनसाहितः अयासन हव्यमोहिते यानो देहि भेषितक स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुव स्व स्वाहा आदितेन्वमग्रस्ताः अनमरेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यजकर्मणि औपासनाग्नौ लाजहोमं होष्ये आदितेन मन्यस्वा अनमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमितप्रसुभा इमान् लाजानामित्यभिकार्याम् ओम इमान् लाजाना बपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् ययन्नार्युबभ्रूतेऽग्नौ लाजाना बपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधीनाकुं रसेनोत्वज्जन्यस्य शुष्मेनोधस्ताममृताकुम् अनु विश्वाबुधत्वजा वयन्धारा बुधन्या इव अतिगाहे महित्विषः इमान् लाजाना बपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् ययन्नार्युपभ्रूतेऽग्नौ लाजाना बपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा इमान् लाजाना बपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् ययन्नार्युपभ्रूतेऽग्नौ लाजाना बपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं स्व स्वाहा ओं भूर्भुव स्व स्वाहा अदितेन्वमग्रस्ताः अनमरेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यजकर्मणि औपासनाग्नौ सर्वप्रायश्चित्तार्थम् अतो देवादिषट्मैष्टमहोमं होष्ये अदितेन मन्यस्वा अनमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमितप्रसुभा ओम अतो देवा अवंतनो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभिस्वाहा इदं विष्णुर्विक्रमे त्रिधानतधेवनं समूढमस्यवागं सुरे स्वाहा त्रीणि पदा विक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि विशदगिरो प्रधानि पुष्पशे इन्द्रस्य युज्यस्सखा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिमे विचक्षुरातरक् स्वाहा तद्विप्रासो विपन्यमो जाग्रवागं सस्समिन्धरे विष्णोर्यत्र मम पदक् स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं स्व स्वाहा ओं भूर्भुव स्व स्वाहा अदितेन्वमग्रस्ताः अनमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यजकर्मणि औपासनाग्नौ कर्मधात्कुञ्जार्थम् उपरिष्टादन्तहोमं होष्ये अदितेन मन्यस्वा अनमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमितप्रसुभा ओं यतस्य कर्मणोऽत्यनेन्द्रियं यद्वान्योनमिहाकरम् अग्निष्टस्विष्टकृत्विद्वान् सर्वकृत्सिष्टकं जोहतं करोतु स्वाहा अग्नये स्विष्टकृते धोतहुताहुतेनां कामानाकं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नाराय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नये सृष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा यन्म आत्मनो मिन्दा भूदग्निस्तत्प्रदाः आर्जातमेधा वितर्षणि स्वाहा पुनरग्निश्चक्षुर्धातरिन्द्रो बृहस्पतिः पुनर्मे अस्मिनायमं चक्षुराधत्तमक्षो स्वाहा इष्टेभ्य स्वाहा वषडनिष्टेभ्य स्वाहा भेषडन्दृष्ट्यै स्वाहा स्कृत्यै स्वाहा दौराद्यै स्वाहा दिमीभ्य स्वाहा तनोभ्य स्वाहा अर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा
येधोऽस्येधि धीमहि स्वाहा समितसितेजो मयधेहि स्वाहा यमस्य धीमहि मृत्योर्मे वाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे वाहि स्वाहा सोमस्य धीमहि चित्तमे वाहि स्वाहा वायोर्धीमहि प्राणान्मे वाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे वाहि स्वाहा सप्तमे अग्ने समितः सप्तदिक्पा सप्तर्षिः सप्तधाम प्रयाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो नीरापणस्वा कृतेन स्वाहा प्रतधान विद्वान् नष्टभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भुक्तं वेदर्भुक्तं जौर्भुक्तं प्रथमे भुक्तं वोषधि वनस्पतिं धर्वाप्सरश्चैव भुक्तं अग्निर्जैनं वेदर्जैनं द्योर्जैनं प्रथमे जैनं वोषधि वनस्पतिं धर्वाप्सरश्चैव जैनं समन्ताम्बरहरः विजाघृतेन समादित्येन वसभिः समृद्धिः समिन्द्रेण विस्मेभिर्देमेभिर्भुक्तां दिव्यं नभो गच्छत यत्स्वाहा आद्यशेषम् इंद्राय जुहोमि स्वाहा अग्निस्त्रप्यदो वेदस्त्रप्यदो द्यौस्त्रप्यदो पृथिवीस्त्रप्यदो ब्रह्माद्यास्त्रप्यन्तां वोषादि वनस्पतिगन्धर्वाप्सरसश्चैव तृप्यन्तां मे दक्षिण पितर्पिता महाप्रपिता महाश्चाक्षय्यमस्तृप्यन्ताम् अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमितप्रासामीः आवाहन देवताभ्यो नमः यदा सुखं यदा स्थानं प्रवेशयामि पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णं मे भूयात् स्वाहा क्षत्ये अक्षेतामासि मामे एक्ष्येष्ठाः वर्षिष्ठाकवरेष्ठो क्रमवचो अपावधीन् त्वेषं वचो अपावधीक स्वाहा ऊर्ध्वं यज्ञं नयितं मारीक्वर्तमत्र मेधामस्मन् पृथिव्या दिवो वा विष्णवतमा पृथिव्या स्वाहा पश्चिमतः परिधिमपनया दक्षिणतः परिधिमपनया उत्तरतः परिधिमपनया पश्चिमतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि सर्वानन्यान् प्रसमूक्ष्य ग्रन्थीन् विस्तृत्यार्भिप्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां पृषदयस्तदिवं गच्छततो नो वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनगुं शुद्ध्यन्तां देवसदनम् भूतिस्मादेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमार्तयो भूतिः आदित्यः सोमो नमः त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषां यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषां दीर्घायुत्वाय बलाय सताय सतञ्च वर्चसे त्रयायुषां त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषां यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषां दीर्घायुत्वाय बलाय सताय सतञ्च वर्चसे त्रयायुषाम् आपोहिष्टामयो भवस्तानपूर्जे तथातन महेरणाय चक्षसे यो वश्यपदमोरसस्तस्य भार्यते हनः उषतीर्वमातरः तस्मारङ्गमामवो यस्य क्षया यजन्वधः आपो जन यथा जनः यत्ते अग्ने तेजस्तेनाहं तेजस्मि भूयासं यत्ते अग्ने वर्चस्तेनाहं वर्चस्मि भूयासं यत्ते अग्ने हरस्तेनाहं हरस्मि भूयासं मयि मेधा मयि प्रजा मयि यज्ञस्तेजो तथा मयि मेधा मयि प्रजा मयि इन्द्रियं तथा मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो तथात् मंत्रहीनं क्रियाहीनं भक्तिहीनं हुदासनाय कृतन्तमयादेव परिपूर्णं ततस्तते प्रायश्चित्तान् यशेषान् होमकर्मात्मकानि मयितान् शेषापशेषाणां कृष्णान् स्मरणं परं कायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि चित्तच्छगनं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनः पाद्यर्घ्याचमनीं समर्पयामि ब्रह्मणे नमः सोमाय नमः यदा सुखं यदा स्थानं प्रवेशयामि अग्निपुरुषाय नमः पुनः पाद्यर्घ्याचमनीं निवेदयामि आच्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
नमो वेङ्कटेशाय ॐ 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 नमो वेङ्कटेशाय ॐ